हरिः ओं श्रीगुरुभ्यो नमः। हरिः ओं। श्रीमूकपञ्चशती आर्याशतकम्। कारणपरचिद्रूपा काञ्चीपुरसीम्नि कामपीठगता काचन विहरति करुणा काश्मीरस्तबककोमलाङ्गलता। कञ्चन काञ्चीनिलयं करधृतकोदण्डबाणसृणिपाशं कठिनस्तनभरनम्रं कैवल्यानन्दकन्दमवलम्बे। चिन्तितफलपरिपोषण चिन्तामणिरेव काञ्चिनिलया मे चिरतरसुचरितसुलभा चित्तं शिशिरयतु चित्सुखाधारा। कुटिलकचं कठिनकुचं कुन्दस्मितकान्तिकुङ्कुमच्छायं कुरुते विहृतिं काञ्च्यां कुलपर्वतसार्वभौमसर्वस्वम्। पञ्चशरशास्त्रबोधन परमाचार्येण दृष्टिपातेन काञ्चीसीम्नि कुमारी काचन मोहयति कामजेतारम्। परया काञ्चीपुरया पर्वतपर्याय पीनकुचभरया परतन्त्रावयमनया पङ्कजसब्रह्मचारिलोचनया। ऐश्वर्यमिन्दुमौलेः ऐकात्म्यप्रकृतिकाञ्चिमध्यगतं ऐन्दवकिशोरशेखरं ऐन्दं पर्यं चकास्ति निगमानां। श्रितकम्पासीमानं शिथिलितपरमशिवधैर्यमहिमानं कलये पाटलिमानं कञ्चन कञ्चुकितभुवनभूमानम्। आदृतकाञ्चीनिलया आद्यामारूढयौवनाटोपाम् आगमवतं सकलिकाम् आनन्दाद्वैतकन्दनीं वन्दे। तुङ्गाभिरामकुचभर शृङ्गारितम् आश्रयामि काञ्चिगतं गङ्गाधरपरतन्त्रं शृङ्गाराद्वैततन्त्रसिद्धान्तं। काञ्चीरत्नविभूषां कामपि कन्दर्पसूतिकापाङ्गीं परमां कलामुपासे परशिववामाङ्कपीठिकासीनां। कम्पातीरचराणां करुणाकोरकितदृष्टिपातानां केलीवनं मनो मे केषांश्चिद्भवतु चिद्विलासानाम्। आम्रतरुमूलवसतेः आदिमपुरुषस्य नयनपीयूषम् आरब्धयौवनोत्सवम् आम्नाय रहस्यमन्तरवलम्बे। अधिकाञ्चि परमयोगिभिः आदिमपरपीठसीम्नि दृश्येन अनुबद्धं मम मानसम् अरुणिम सर्वस्वसम्प्रदायेन। अङ्कितशङ्करदेहाम् अङ्कुरितोरोजकङ्कणाश्लेषैः अधिकाञ्चि नित्यतरुणी अत्राक्षं काञ्चिदद्भुतां बालां। मधुरधनुषा महीधरजनुषा नन्दामि सुरभिबाणजुषा चिद्वपुषा काञ्चीपुरे केलिजुषा बन्धुजीवकान्तिमुषा। मधुरस्मितेन रमते मांसलकुचभारमन्दगमनेन मध्ये काञ्चि मनो मे। मनसिज साम्राज्यगर्वबीजेन। धरणिमयीं तरणिमयीं पवनमयीं गगनदहनहोतृमयीं अम्बुमयीं इन्दुमयीं अम्बाम् अनुकम्पम् आदिमाम् ईक्षे। लीनस्थितिमुनिहृदये ध्यानस्तिमितं तपस्यदुपकम्पं पीनस्तनभरमीडे मीनध्वजतन्त्रपरमतात्पर्यम्। श्वेतामन्थरहसिते माता मध्ये च वाङ्मनोतीता शीतालोचनपाते स्फीता कुचसीम्नि शाश्वती माता। पुरतः कदानुकरवै पुरवैरी विमर्दपुलिकिताङ्गलतां पुनतीं काञ्चीदेशं पुष्पायुधवीर्यसरसपरिपाटीं। पुण्या कापि पुरन्ध्री पुङ्खितकन्दर्पसम्पदा वपुषा पुलिनचरी कम्पायाः पुरमथनं पुलकनिचुलितं कुरुते। तनिमाद्वैतबलग्नं तरुणारुणसम्प्रदायतनुलेखं तटसीमनिकम्पायाः तरुणिम सर्वस्वम् आद्यमद्राक्षम्। पौष्टिककर्मविपाकं पौष्पशरं सविधसीम्निकम्पायाः अत्राक्षमात्तयौवनम् अभ्युदयं कञ्चिदर्धशशिमौलेः। संशितकाञ्चीदेशे सरसिज दौर्भाग्यजाग्रदुत्तंसे संविन्मये विलीये सारस्वत पुरुषकार साम्राज्ये। मोदितमधुकरविशिखं स्वादिमसमुदायसारकोदण्डम् आदृतकाञ्चीखेलनम् आदिमम् आरुण्यभेदमाकलये। उररीकृतकाञ्चीपुरीम् उपनिषदरविन्दकुहरमधुधाराम् उन्नम्रस्तनकलशीम् उत्सवलहरीम् उपास्महे शम्भोः। येन शिशुदीर्घलोचनं येन परिपन्थि सन्ततं भजताम् एकाम्रनाथ जीवितम् एवं पददूरमेकमवलम्बे। स्मयमानमुखं काञ्चीम् अयमानं कमपि देवताभेदं दयमानं वीक्ष्य मुहुः वयमानन्दामृताम्बुधौ मग्नाः। कुतुकजुषि काञ्चीदेशे कुमुदतपोराशिपाकशेखरिते कुरुते मनोविहारं कुलगिरिपरिभृडकुलैकमणिदीपे। वीक्षे महि काञ्चीपुरे विपुलस्तनकलशगरिमपरवशितं विद्रुमसहचरदेहं विभ्रमसमवायसारसन्नाहम्। कुरुविन्दगोत्रगात्रं कूलचरं कमपि नौमि कम्पायाः कूलङ्कषकुचकुम्भं कुसुमायुधवीर्यसारसंरम्भम्। कुड्मलितकुचकिशोरैः कुर्वाणै काञ्चिदेशसौहार्दं कुङ्कुमशोणैर्निचितं कुशलपथं शम्भुसुकृतसम्भारैः। अङ्कितकचेन केनचिद् अन्धं करणौषधेन कमलानाम् अन्तःपुरेण शम्भोः अलङ्क्रिया कापि कल्प्यते काञ्च्याम्। उररी करोमि सन्ततम् ऊष्मलफालेन लालितं पुंसा उपकम्पमुचितखेलनम् ऊर्वीधरवंशसम्पदुन्मेषम् अङ्कुरितस्तनकोरकम् अङ्कालङ्कारमेकचूतपतेः आलोके महिकोमलम् आगमसंलापसारयाथार्थ्यम् पुञ्जितकरुणमुदञ्चित शिञ्जितमणिकाञ्चि किमपि काञ्चिपुरे मञ्जरितमृदुलहासं पिञ्जरतनुरुचिपिनाकिमूलधनम् लोलहृदयोऽस्मि शम्भोः लोचनयुगलेन लेह्यमानायां लालितपरमशिवायां लावण्यामृततरङ्गमालायाम् मधुकरसहचरचिकुरैः मदनागमसमयदीक्षितकटाक्षैः मण्डितकम्पातीरैः मङ्गलकन्दैर्ममास्तु सारूप्यम् वदनारविन्दवक्षो वामाङ्कतटी वंशवदीभूता पुरुषत्रितये त्रेधा पुरन्ध्रिरूपा त्वमेव कामाक्षी। बाधाकरीं भवाब्धेः आधाराद्यम्बुजेषु विचरन्तीम् आधारीकृतकाञ्चीं बोधामृतवीचिमेव विमृशामः। कलयां यन्तः कलयाङ्कितमौलिम् अमलचिद्वलयाम् अलयाम् आगमपीठी निलयां वलयाङ्कसुन्दरीमम्बां शर्वादिपरमसाधक गुर्वानीताय कामपीठजुषे सर्वाकृतये शोणिम गर्वायास्मै समर्प्यते हृदयम्। समया सान्ध्यमयूखैः समया बुद्ध्या सदैव शीलितया उमया काञ्चीरतया न मया लभ्येत किं नु तादात्म्यम्। जन्तोस्तव पदपूजन सन्तोषतरङ्गितस्य कामाक्षी बन्धो यदि भवति पुनः सिन्धोरम्भः सुबम्भ्रमिति शीला। कुण्डलिकुमारि कुटिले चण्डी चराचर सवित्रि चामुण्डे गुणिनी गुहारिणी गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षी। अभिधाकृतिर्भिधाकृतिः अचिदाकृतिरपि चिदाकृतिर्मातः अनहन्ता त्वमहन्ता भ्रमयसि कामाक्षि शाश्वती विश्वम्। शिव शिव पश्यन्ति समं श्रीकामाक्षी कटाक्षिताः पुरुषाः विपिनं भवनममित्रं मित्रं लोष्टं च युवति बिम्बोष्टम्। कामपरिपन्थि कामिनी कामेश्वरी कामपीठमद्यगते कामदुघा भवकमले कामकले कामकोटि कामाक्षी। मध्ये हृदयं मध्ये निटिलं मध्ये शिरोऽपि वास्तव्यां चण्डकरशक्रकार्मुक चन्द्रसमाभां नमामि कामाक्षीम्। अधिकाञ्चिकेलिलोलैः अखिलागमयन्त्रतन्त्रमन्त्रमयैः अतिशीतं मम मानसम् असमशरद्रोहि जीवनोपायैः। नन्दति मम हृदि काचन मन्दिरयन्ति निरन्तरं काञ्चीम् इन्दुरविमण्डलकुचा बिन्दुवियन्नादपरिणता तरुणी। शम्पालता सवर्णं सम्पादयितुं भवज्वरचिकित्सां लिम्पामि मनसि किञ्चन कम्पातटरोहि सिद्धभैषज्यम्। अनुमितकुचकाठिन्याम् अधिवक्षपीठमङ्गजन्मरिपोः आनन्ददां भजेताम् आनङ्गब्रह्मतत्त्वबोधसिराम्। ऐक्षिषि पाशाङ्कुशधर हस्तान्तं विस्मयार्हवृत्तान्तम् अधिकाञ्चि निगमवाचसां सिद्धान्तं शूलपाणिशुद्धान्तम्। आहितविलासभङ्गीम् आब्रह्मस्तम्भशिल्पकल्पनया आश्रितकाञ्चीमतुलाम् आद्या विस्फूर्तिमाद्रिहे विद्याम्। मूकोऽपि जटिलदुर्गति शोकोऽपि स्मरति यः क्षणं भवति एको भवति स जन्तुः लोकोत्तरकीर्तिरेव कामाक्षी। पञ्चदशवर्णरूपं कञ्चन काञ्ची विहारधौरेयं पञ्चशरीयं शम्भोः वञ्चनवैदग्ध्यमूलम् अवलम्बे। परिणतिवतीं चतुर्धा पदवीं सुधियां समेत्य सौषुम्नीं पञ्चाशदर्णकल्पित पदशिल्पां त्वां नमामि कामाक्षी। आदिक्षन्मम गुरुराडाधि क्षान्ताक्षरात्मिकां विद्यां स्वाधिष्ठचापदण्डां नेदिष्ठामेव कामपीठगताम्। तुष्यामि हर्षितस्मरशासनया काञ्चीपुरीकृतासनया स्वासनया सकलजगत् भासनया कलितशम्बरासनया। प्रेमवती कम्पायां स्थेमवती यति मनसु भूमवती सामवती नित्यगिरा सोमवती शिरसि भाति हैमवती। कौतुकिना कम्पायां कौसुमचापेन कीलितेनान्तः कुलदैवतेन महता कुड्मलमुद्रां धुनोतु नः प्रतिभा। यूना केनापि मिलत् देहा स्वाहा सहाय तिलकेन सहकारमूलदेशे संविद्रूपा कुटुम्बिनी रमते। कुसुमशरगर्वसम्पत्कोश गृहं भाति काञ्चीमध्यगतं स्थापितमस्मिन् कथमपि गोपितमन्तर्मया मनोरत्नम्। दग्धषडध्वारण्यं दरधलितकुसुम्भसम्भृतारुण्यं कलहे नवतारुण्यं कम्पातटसीम्नि किमपि कारुण्यम्। अधिकाञ्चिवर्धमानाम् अतुलां करवाणिपारणाम् अक्ष्णोः आनन्दपाकभेदाम् अरुणिमपरिणामगर्वपल्लविताम्। बाणसृणिपाशकार्मुक पाणिममुं कमपि कामपीठगतं येन धरकोणचूडं शोणिमपरिपाकभेदमाकलये। किं वा फलति ममान्यैः बिम्बाधरचुम्बिमन्दहासमुखी सम्बाधकरी तमसाम् अम्बा जागर्ति मनसि कामाक्षी। मञ्चे सदाशिवमये परशिवमय ललितपौष्पपर्यङ्के अधिचक्रमध्यमास्ते कामाक्षी नाम किमपि मम भाग्यम्। लक्ष्योऽस्मि कामपीठिलासिकया घनकृपाम्बुराशिकया श्रुतियुवतिकुन्तलीमणिमालिकया तुहिनशैलबालिकया लीये पुरहरजाये माये तव तरुणपल्लवच्छाये चरणे चन्द्राभरणे काञ्चीशरणे नतार्तिसंहरणे मूर्तिमतिमुक्तिबीजे मूर्धिस्तबकितचकोरसाम्राज्ये मोदितकम्पाकूले मुहुर्मुहुर्मनसि मुमुदिशास्माकम् वेदमयीं नादमयीं बिन्दुमयीं परपदोद्यदिन्दुमयीं मन्त्रमयीं तन्त्रमयीं प्रकृतिमयीं नौमि विश्वविकृतिमयीं पुरमथनपुण्यकोटि पुञ्जितकविलोकसूक्तिरसधाटी मनसि मम कामकोटि विहरतु करुणा विपाकपरिपाटी कुटिलं चटुलं पृथुलं मृदुलं कचनयनजघनचरणेषु अवलोकितम् अवलम्बितम् अधिकम्पात्तटममेयमस्माभिः प्रत्यङ्मुख्या दृष्ट्या प्रसाददीपाङ्कुरेण कामाक्ष्याः पश्यामि निस्तुलमहो पचेलिमं किमपि परशिवोल्लासम् विद्ये विधातृविषये कात्यायनी काली कामकोटिकले भारति भैरवि भद्रे शाकिनि शाम्भवी शिवे स्तुवे भवती मालिनि महेशचालिनि काञ्चीखेलिनि विपक्षकालिनि ते शूलिनि विद्रुमशालिनि सुरजनपालिनी कपालिनी नमोऽस्तु। देशिक इति किं शङ्के तत्तादृक् तव नु तरुणिमोन्मेषः कामाक्षि शूलपाणेः कामागमसमययज्ञदीक्षायाम् वेतण्डकुम्भडम्भर वैतण्डिककुचभरार्तमध्याया कुङ्कुमरुचे नमस्यां शङ्करनयनामृताय रचयामः। अधिकाञ्चितमणिकाञ्चन काञ्चीम् अधिकाञ्चिकाञ्चिदद्राक्षम् अवनतजनानुकम्पाम् अनुकम्पानुकूलमस्मदनुकूलाम् परिचितकम्पातीरं पर्वतराजन्यसुकृतसन्नाहं परगुरुकृपया वीक्षे परमशिवोत्सङ्गमङ्गलाभरणम्। दग्धमदनस्य शम्भोः प्रथीयसि ब्रह्मचर्यवैदग्धीं तव देवि तरुणिमश्री चतुरिमपाको न चक्षमे मातः। मदजलतमालपत्रा वसनितपत्रा कराधृतखनित्रा विहरति पुलिन्दयोषा गुञ्जा भूषा फणीन्द्रकृतवेषा। अङ्केषु किनी गीते कौतुकिनी परिसरे च गायकिनी जयसि सविधेम्भ भैरव मण्डलिनी श्रवसि शङ्खकुण्डलिनी। प्रणतजनतापवर्गा कृतबहुसर्गा ससिंहसंसर्गा कामाक्षि मुदितभर्गा हतरिपुवर्गा त्वमेव सा दुर्गा। श्रवणचले द्वे तण्डा समरोद्दण्डा धुता सुरशिखण्डा देवी कलितान्त्रषण्डा। धृतनरमुण्डा त्वमेव चामुण्डा। उर्वीधरेन्द्रकन्ये दर्वीभरितेन भक्तपूरेण गुर्वीम् अकिञ्चनार्तिं खर्वी कुरुषे त्वमेव कामाक्षि। ताडितरिपुपरिपीडन भयहरण निपुणहलमुसला क्रोडपते भीषणमुखी क्रीडसि जगति त्वमेव कामाक्षि। स्मरमथनवर्णलोला मन्मथहेला विलासमणिशाला कनकरुचिचौर्यशीला त्वमम्ब बाला कराब्जधृतमाला। विमलपटी कमलकुटी पुस्तकरुद्राक्षशस्तहस्तपुटी कामाक्षि पक्ष्मलाक्षी कलितविपञ्ची विभासि वैरिञ्ची। कुङ्कुमरुचिपिङ्गम् असृक्पिङ्किलमुण्डालिमण्डितं मातः जयति तव रूपधेयं जपपटपुस्तकवराभयकराब्जम्। कनकमणिकलितभूषा कालाय सकलहशीलकान्तिकलां कामाक्षि शीलये त्वां कपालशूलाभिरामकरकमलाम्। लोहितिमपुञ्जमध्ये मोहितभुवनं मुदा निरीक्षन्ते वदनं तव कुचयुगलं काञ्ची सीमां च केऽपि कामाक्षी। जलधिद्विगुणितहुतवः दिशा दिनेश्वरकलाश्विनेयदलैः नलिनैर्महेशि गच्छसि सर्वोत्तरकरकमलदलममलम्। सत्कृतदेशिकचरणाः सबीजनिर्बीजयोगनिःश्रेण्या अपवर्गसौधवलभीम् आरोहन्त्यम्ब केऽपि तव कृपया। अन्तरपि बहिरपि त्वं जन्तु ततेरन्तकान्तकृदहन्ते चिन्तितसन्तानवतां सन्ततमपि तन्तनीषि महिमानम्। कलमञ्जुलवागनुमित गलपञ्जरगतशुकग्रहोत्कण्ठ्यात् अम्बरदनाम्बरं ते बिम्बफलं शम्बरारीणान्यस्तम्। जय जय जगदम्ब शिवे जय जय कामाक्षि जय जयाद्रिसुते जय जय महेशदयिते जय जय चिद्गगनकौमुदीधारे। आर्याशतकं भक्त्या पठताम् आर्या कटाक्षेण निस्सरति वदनकमलात् वाणी पीयूषधोरणी दिव्या। इति श्रीमूककविसार्वभौमकृतौ पञ्चशत्याम् आर्याशतकं सम्पूर्णम्।